अथैकोनविंशः सर्गः। राघवेणाभये दत्ते सन्नतो रावणानुजः। विभीषणो महाप्राज्ञो भूमिम् समवलोकयत्। खात्पपातावनिम् हृष्टो भक्तैरनुचरः सः। स तु रामस्य धर्मात्मा निपपात विभीषणः। पादयोर्निपपाताथ चतुर्भिः सह राक्षसैः। अब्रवीच्च तदा वाक्यम् रामम् प्रति विभीषणः। धर्मयुक्तम् च युक्तम् च साम्प्रतम् सम्प्रहर्षणम्। अनुजो रावणस्याहम् तेन चास्म्यवमानितः। भवन्तम् सर्वभूतानाम् शरण्यम् शरणम् गतः। परित्यक्ता मया लङ्का मित्राणि च धनानि च। भवद्गतम् हि मे राज्यम् जीवितम् च सुखानि च। तस्य तद्वचनम् श्रुत्वा रामो वचनमब्रवीत्। वचसा सान्त्वयित्वैनम् लोचनाभ्याम् पिबन्निव। आख्याहि मम तत्त्वेन राक्षसानाम् बलाबलम्। एवमुक्तम् तदा रक्षो रामेणाक्लिष्टकर्मणा। रावणस्य बलम् सर्वमाख्यातुमुपचक्रमे। अवध्यः सर्वभूतानाम् गन्धर्वोरगपक्षिणाम्। राजपुत्रदशग्रीवो वरदानात् स्वयम्भुवः। रावणानन्तरो भ्राता मम ज्येष्ठश्च वीर्यवान्। कुम्भकर्णो महातेजः शक्रप्रतिबलो युधि। रामसेनापतिस्तस्य प्रहस्तो यदि ते श्रुतः। कैलासे येन समरे मणिभद्रः पराजितः। बद्धगोधाङ्गुलित्राणस्त्ववध्यकवचो युधि। धनुरादाय यस्तिष्ठन्न दृश्यो भवतीन्द्रजित्। सङ्ग्रामे सुमहद्व्यूहे तर्पयित्वा हुताशनम्। अन्तर्धानगतः श्रीमानिन्द्रजिद्धन्ति राघव। महोदरमहापार्श्वौ राक्षसश्चाप्यकम्पनः। अनीकपास्तु तस्यैते लोकपालसमायुधि। दशकोटिसहस्राणि रक्षसाम् कामरूपिणाम्। मांसशोणितभक्ष्याणाम् लङ्कापुरनिवासिनाम्। सतैस्तु सहितो राजा लोकपालानयोधयत्। सह देवैस्तु ते भग्ना रावणेन दुरात्मना। विभीषणस्य तु वचस्तच्छ्रुत्वा रघुसत्तमः। अन्वीक्ष्य मनसा सर्वमिदम् वचनमब्रवीत्। यानि कर्मापदानानि रावणस्य विभीषण। आख्यातानि च तत्त्वेन ह्यवगच्छामि तान्यहम्। अहम् हत्वा दशग्रीवम् सप्रहस्तम् सहात्मजम्। राजानम् त्वाम् करिष्यामि सत्यमेतत् शृणोतु मे। रसातलम् वा प्रविशेत् पातालम् वापि रावणः। पितामहसकाशम् वा न मे जीवन् विमोक्ष्यते। अहत्वा रावणम् सङ्ख्ये सपुत्रजनबान्धवम्। अयोध्याम् न प्रवेक्ष्यामि त्रिभिस्तैर्भ्रातृभिः शपे। श्रुत्वा तु वचनम् तस्य रामस्याक्लिष्टकर्मणः। शिरसा वन्द्यधर्मात्मा वक्तुमेवम् प्रचक्रमे। राक्षसानाम् वधे साह्यम् लङ्कायाश्च प्रदर्शने। करिष्यामि यथा प्राणम् प्रवेक्ष्यामि च वाहिनीम्। इति ब्रुवाणम् रामस्तु परिष्वज्य विभीषणम्। अब्रवील्लक्ष्मणम् प्रीतः समुद्राज्जलमानय। तेन चेमम् महाप्राज्ञमभिषिञ्च विभीषणम्। राजानम् रक्षसाम् क्षिप्रम् प्रसन्ने मयि मानद। एवमुक्तस्तु सौमित्रिरभ्यषिञ्चद्विभीषणम्। मध्ये वानरमुख्यानाम् राजानम् राजशासनात्। तम् प्रसादम् तु रामस्य दृष्ट्वा सद्यः प्लवङ्गमाः। प्रचुक्रुशुर्महात्मानम् साधु साध्विति चाब्रुवन्। अब्रवीच्च हनूमांश्च सुग्रीवश्च विभीषणम्। कथम् सागरमक्षोभ्यम् तरामवरुणालयम्। सैन्यैः परिवृताः सर्वे वानराणाम् महौजसा। उपायैरभिगच्छाम यथा नदनदीपतिम्। तरामतरसा सर्वे ससैन्यावरुणालयम्। एवमुक्तस्तु धर्मात्मा प्रत्युवाच विभीषणः। समुद्रम् राघवो राजा शरणम् गन्तुमर्हति। खानितः सगरेणायमप्रमेयो महोदधिः।
कर्तुमर्हति रामस्य ज्ञातेः कार्यम् महोदधिः। एवम् विभीषणेनोक्तो राक्षसेन विपश्चिता आजगामाथ सुग्रीवो यत्र रामः स लक्ष्मणः। ततश्चाख्यातुमारेभे विभीषणवचः शुभम् सुग्रीवो विपुलग्रीवः सागरस्योपवेशनम्। प्रकृत्या धर्मशीलस्य रामस्यास्याप्यरोचत स लक्ष्मणम् महातेजाः सुग्रीवम् च हरीश्वरम्। सत्क्रियार्थम् क्रियादक्षम् स्मितपूर्वमभाषत विभीषणस्य मन्त्रोऽयम् मम लक्ष्मण रोचते। सुग्रीवः पण्डितो नित्यम् भवान् मन्त्रविचक्षणः उभाभ्याम् सम्प्रधार्यार्थम् रोचते यत्तदुच्यताम्। एवमुक्तौ ततो वीरा बभू सुग्रीवलक्ष्मणौ समुदाचारसंयुक्तमिदम् वचनमूचतुः। किमर्थम् नौ नरव्याघ्र न रोचिष्यति राघव विभीषणेन यत्तूक्तमस्मिन् काले सुखावहम्। अबध्वा सागरे सेतुम् घोरेऽस्मिन् वरुणालये लङ्कानासादितुम् शक्या सेन्द्रैरपि सुरासुरैः। विभीषणस्य शूरस्य यथार्थम् क्रियताम् वचः अलम् कालात्ययम् कृत्वा सागरोऽयम् नियुज्यताम्। यथा सैन्येन गच्छाम पुरीम् रावणपालिताम्। एवमुक्तः कुशास्तीर्णे तीरे नदनदीपतेः संविवेश तदा रामो वेद्यामिव हुताशनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19 सर्गः।